स्वयं दत्तः इति कश्चन भवति पुत्रः मातापितृविहीनो यः त्यक्तो वा स्याद् अकारणात् आत्मानं स्पर्शेद् यस्मै स्वयं दत्तस्तु सस्मृतः। मातापितृविहीनः, मातापि मरणं गता पितापि मरणं गतः, तर्हि मातापितृभ्यां सह विहीनो भवति। अथवा निष्कारणं मातापितरौ यं पुत्रं परित्यजतः स तु पुत्रः परित्यक्तः भवति। सः पुनः किं करोति? सः पुत्रः स्वयमेव अन्यं पुरुषं प्रति गत्वा अहं भवतां पुत्रो भवामि इति स्वात्मानं स्वयमेव यं प्रति प्रयच्छति सः पुत्रः स्वयं दत्तः इत्युच्यते। अतः स्वयं दत्तो नाम तादृशः स्वात्मानं स्वयमेव अन्यं प्रति समर्पयति। आत्मानं स्पर्शयेत् यस्मै स्वयं दत्तस्तु सस्मृतः इति वर्तते। मनुस्मृतौ एतत् सर्वम् उक्तं वर्तते। एते सर्वेऽपि श्लोकाः मनुस्मृतौ उपलभ्यन्ते। क्रीणीयात् यस्त्वपत्यार्थं मातापित्रोर्यमन्तिकात् स क्रीतकः सुतस्तस्य सदृशो असदृशोऽपि वा इत्युच्यते। तत्र समानजातीयः भवतु असमानजातीयो वा भवतु अन्यं पुरुषं प्रति धनं दत्वा तस्य पुत्रं यः क्रीणाति, यः स्वयं स्वीकरोति, धनं दत्वा यः स्वीकरोति सः पुनः स तु पुत्रः क्रीतकः पुत्रः इत्युच्यते। क्रीणीयात् यस्तु अपत्यार्थं, यतः अस्य पुनः पुत्रो नास्ति, अतः पुत्रो मम भवेत् इति इच्छया मातापित्रोः यमन्तिकात् स क्रीतकस्तस्य सदृशः असदृशोऽपि वा, सः तज्जातीयो वा भवतु अन्यजातीयो वा भवतु, परन्तं पुत्रः अपेक्षितः इति दृष्ट्या धनं दत्वा क्रयणं कृतवान्। पुत्रम् एव यदा वस्तु वयं क्रीणामः तद्वदेव पुत्रमेव स्वीकृतवान् सः, अतः सः क्रीतकपुत्रः इत्युच्यते। सदृशं तु प्रकुर्याद्यं गुणदोषविचक्षणं पुत्रं पुत्रगणैर्युक्तं स विज्ञेयश्च कृत्रिमः इत्युच्यते। परन्तु इदानीम् एवमुच्यते, अन्येषां कश्चन पुत्रः वर्तते, अस्य पुनः पुत्रो नास्ति, सः स तु पुत्रः तस्य भ्रातुः पुत्रः भवेत् अथवा भगिन्याः पुत्रो वा भवेत्, अथवा समानजातीयः सः अन्येषां पुत्रः भवति। तं पुत्रं कश्चित् पुरुषः स्वीकरोति। कुतः स्वीकरोति इति चेत् तस्य उत्तरत्र श्राद्धादिक्रियायाः सम्पादनार्थं कश्चन पुत्रः आवश्यको भवति। तथा करणम् अतिसमीचीनम् इति भावनया। यदि यः कोऽपि पुत्र एव न भवति, अस्माकं श्राद्धादिकं कः करोति उत्तरत्र मरणानन्तरम् इति विचिन्त्य सः स्वभ्रातृपुत्रं वा अथवा भगिनीपुत्रं वा अथवा अन्येषां बन्धूनां समानजातीयानां पुत्रं वा यदि सः स्वीकरोति
सः सतु पुत्रः कृत्रिमपुत्रः इत्युच्यते। यतः सपुत्रः अस्य पुत्रो न, परन्तु स्वपुत्रत्वेन स्वीकृतवान् वर्तते, अतः स तु क्रीतपुत्रः इत्युच्यते। एतेषु पुत्रेषु मध्ये कः पुत्रः प्रमुखः श्रेष्ठः कः भवति इति चेत् औरसपुत्रः इति यः वर्तते सः पुनः अत्यन्तं श्रेष्ठो भवति इति मनुरेव उच्यते। क्षेत्रजादीन् सुतान् एतान् एकादश यथोदितान् पुत्रप्रतिनिधीन् आहुः क्रियालोपान् मनीषिणः एतद् उच्यते। औरसः पुत्रः इति प्रथमपुत्रः समानजातीयायां स्त्रियां समानजातीयेन पुरुषेण यः पुत्रः उत्पद्यते सः तस्य दायभागं स्वीकर्तुम् अर्हो भवति। स तु पुत्रः औरसपुत्रो भवति। औरसपुत्रं विहाय अन्ये ये क्षेत्रजाः पुत्राः इति एकादशविधपुत्रान् यान् अत्र परिगणिताः ये पुत्राः अत्र परिगणिताः वर्तन्ते तेषां पुत्राणामपि पुत्रत्वं वर्तते, परन्तु औरसपुत्रस्य प्रतिनिधिरूपेण ते पुत्राः इत्येव उच्यन्ते। कुतः श्राद्धादिक्रियाणां कदाचित् लोपः न भवेत्। पुरुषैः पितृऋणम् इति यद्वर्तते तस्य ऋणस्य परिहारः अस्माभिः करणीयः इति दृष्ट्या पितृऋणलोपः न भवेत् इति दृष्ट्या औरसपुत्रस्य प्रतिनिधीन् अन्यान् पुत्रान् अत्र उवाच मनुः। अतः क्षेत्रजादिपुत्राः ये सन्ति ते सर्वेपि पुत्राः पुत्रप्रतिनिधयः मुख्यपुत्राः इति नोच्यन्ते। गौणपुत्राः ते कार्यार्थं स्वीकृताः ते पुत्राः। मुख्यपुत्रः कः औरसपुत्रः एव इत्युच्यते। संस्कारवचनान्येषां युगान्तरपराणि संस्कारस्य निषिद्धत्वात् एतेषां च कलौ युगे क्षेत्रजो गर्हितः सद्भिः तथा भुवनर्भवः खानीनश्च सहोडश्च कूडयः पुत्रिकासुतः दत्तापविद्धक्रीतश्च दत्तात्मा कृत्रिमस्तथा निषिद्धेषु येषु पुत्रेषु दत्तो ग्राह्यः कलौ युगे इति उच्यते। अत्र औरसपुत्रः प्रथमः, अनन्तरं क्षेत्रजः, दत्तपुत्रः, कृत्रिमः, गूढोत्पन्नः, अपविद्धः इति षट् पुत्राः ये सन्ति ते दायादाः अर्थात् पितृधनस्य भागिनः भवन्ति। पिण्डदानस्य अधिकारिणः एते भवन्ति। कानीनः वर्तते, सहोडः वर्तते, क्रीतः वर्तते, पौनर्भवः वर्तते, स्वयं दत्तः, शूद्रात् समुत्पन्नः शौद्रः, एते षड्विधाः पुत्राः पुनः अदायदाः दायभागं न अदन्ति, अतः अदायदाः इत्युच्यन्ते। अर्थात् पितृधनस्य भागिनः एते पुत्राः न भवन्ति, तिलोदकदानार्थम् अधिकारिणः भवन्ति। तत्रापि औरसपुत्रं विहाय क्षेत्रजादी एकादशपुत्राः ये सन्ति तेषां पुत्राणां संस्काराः ये वर्तन्ते ते संस्काराः तेषामपि पुत्राणां
संस्काराः आवश्यकाः इति शास्त्रवचनानि वर्तन्ते। परन्तु औरसपुत्रं विहाय इतरपुत्राणां पुनः संस्कारः कदा आसीत्? एतत् सर्वं द्वापरयुगे, त्रेतायुगे, कृतयुगे आसीत्। इदानीम् अस्मिन् कलियुगे पुनः अस्मिन् कलियुगे औरसपुत्रं विहाय अन्येषां पुत्राणां कलियुगे संस्काराः न भवन्ति। ते संस्कार अर्हाः न भवन्ति इति उक्तम्। एवञ्च अत्र संस्काराः वर्तन्ते इति उक्तं किल इति चेत् युगान्तर अभिप्रायेण एतेषां संस्काराः वर्तन्ते। परन्तु कलौ युगे औरसं विहाय अन्येषां पुत्राणां कृते संस्काराः न भवन्ति। हरे नमः। अत्र एतेषु पुत्रेषु क्षेत्रजपुत्रः इति यः वर्तते तस्य पुनः कलियुगे तस्य नियतं श्रूयते। यदा पतिः मृतो भवति अथवा मरणोन्मुखः वर्तते तदानीं तत् अनुजेन अथवा अन्येन पुत्रादिकं यदि सा स्त्री प्राप्नोति तदत्यन्तं निन्दनीयं कर्म भवति कलौ युगे। एवमेव पौनर्भवपुत्रः कलियुगे निषिद्धः। पतिना या परित्यक्ता वर्तते अथवा विधवा स्त्री या वर्तते तस्याः विधवायाः स्त्रियः द्वितीयविवाहः भवति। तस्यां समुत्पन्नः यः पुत्रः वर्तते सः पौनर्भवः इत्युच्यते। पौनर्भवपुत्रोऽपि कलियुगे निषिद्धः इत्युच्यते। एवं पुत्रिकापुत्रः, दत्तपुत्रः, अपविद्धः, क्रीतः, स्वयं दत्तः, कृत्रिमः एते पुत्राः सर्वे कलौ युगे निषिद्धाः वर्तन्ते। एवञ्च निषिद्धेषु एतेषु पुत्रेषु मध्ये अथापि यदि औरसपुत्रो न भवति किं कुर्मः? अन्ये पुत्राः यदि निषिद्धाः भवन्ति कलौ युगे का गतिः इति प्रश्ने अतः कलौ युगे पुनः यदि औरसपुत्रो न भवति तर्हि दत्तपुत्रः इति यः वर्तते स तु समीचीनः। तस्य सर्वोऽप्यधिकारः भवति। सः दायभागमपि अस्ति। सः संस्कारम् अर्हति सः। अतः दत्तपुत्रस्य विषये कलियुगे ग्राह्यत्वम् उक्तम्। तदेव उच्यते उक्तं च कलिवर्ज्यनिरूपणे दत्तौरस इतरेषां च पुत्रत्वेन परिग्रहः। कलौ एते वर्ज्याः इति निरूपणप्रकरणे अयं विषयः प्रस्तुतो वर्तते। दत्तपुत्रः औरसपुत्रः एतौ द्वौ पुत्रौ विहाय पुनः इतरपुत्रान् पुत्रत्वेन परिग्रहणं कलियुगे वर्ज्यम् इति उक्तम्। मनुः सम्प्राह दत्तस्य स्वीकारं च सनाभिषु ब्राह्मणानां सपिण्डेषु कर्तव्यः पुत्रसङ्ग्रहः तदलाभेऽथ गोत्रेषु च न चान्यत्र तु कारयेत्। क्षत्रियाणां सजातौ वा गुरुगोत्रसमेऽपि वा वैश्यानां वैश्यजातेषु शूद्राणां शूद्रजातिषु सर्वेषामेव वर्णानां ज्ञातिष्वेव न चान्यथा। एतदपि उच्यते। इदानीं दत्तकपुत्रः इति वर्तते। दत्तपुत्रः वर्तते किल। मनुः वदति दत्तपुत्रस्य स्वीकारविषये
सपिण्डेष्वेव दत्तपुत्रः इति दत्तकपुत्रस्य स्वीकरणम् उच्यते। ब्राह्मणेषु पुनः विशेषरूपेण ये सपिण्डाः वर्तन्ते, सगोत्राः वर्तन्ते, दायादाः इति ये वर्तन्ते, तेभ्यः एव एकस्मात् पुत्रस्य संग्रहणं करणीयम्। अर्थात् दत्तकस्वीकारः तत्रैव भवेत्। यदि सपिण्डाः न भवन्ति सगोत्रेषु मध्ये दत्तकपुत्रस्य स्वीकारः भवेत्। अन्यस्मात् ब्राह्मणपुरुषः दत्तकपुत्र स्वीकरणे यदि मनः करोति तर्हि वैश्यपुत्रस्य क्षत्रियस्य वा पुत्रस्य दत्तकपुत्रत्वेन स्वीकरणं निषिद्धं कलौ युगे इत्युच्यते। अतः तथा दत्तस्वीकारः न भवेत्। अन्यस्मात् पुनः दत्तकस्वीकारः न भवेत् इत्युच्यते। क्षत्रियजातीयाः किं कुर्वन्ति इति चेत् क्षत्रियेष्वपि सजातीयेषु क्षत्रियजातीयेषु अथवा स्वगुरुगोत्रेषु समुत्पन्नाः ये पुत्राः सन्ति तान् एव दत्तकपुत्रत्वेन स्वीकरणं श्रेयः। तथैव करणीयम्। वैश्याः वैश्यजातौ समुत्पन्नाः ये अन्ये पुत्राः सन्ति तान् एव दत्तकपुत्रत्वेन स्वीकरणम् आवश्यकम्। एवञ्च सर्वेषु अपि वर्णेषु तत्तद् बान्धवेषु मध्ये दत्तकस्वीकारः श्रेयस्करः, तदेव करणीयम्। इतरता न कर्तव्यम् इति मनोः अभिप्रायः। यत्तु भ्रातॄणाम् एकजातानाम् एकश्चेत् पुत्रवान् भवेत् सर्वे ते तेन पुत्रेण पुत्रिणो मनुरब्रवीत् इति। इदानीम् एकस्मात् पितुः सकाशात् पञ्च सहोदराः पञ्चपुत्राः समुत्पद्यन्ते। ते सर्वेऽपि पुत्राः सहोदराः इत्युच्यन्ते। तत्र एकस्य पुत्रः न भवति, अन्येषां कदाचित् पुत्राः भवेयुः, अथवा चतुर्णाम् अपि सहोदराणां मध्ये पुत्राः न भवन्ति, एकस्य पुत्रः वर्तते। एवञ्चेत् अयमेव पुत्रः सर्वेषां पुत्रत्वेन परिगणनीयः। भ्रातॄणाम् एकजातानाम् एकश्चेत् पुत्रवान् भवेत्। एकः यदि पुत्रं प्राप्नोति तर्हि तेनैव पुत्रेण अन्येपि पुत्रवन्तः भवन्ति। अतः अन्येषां पितृव्यादीनां समेषाम् अन्येषां श्राद्धाधिकारः तस्य एकस्य पुत्रस्यैव वर्तते मुख्यतया इति मनुः वदति। मनुस्मृतौ एवमुक्तम्। अतः सहोदरस्य पुत्रं स्वीकृत्य तद्भ्रातृपुत्राणां पुत्रस्वीकारपरम् न पुनस्तेनैव पुत्रत्व प्रतिपादनपरम् इति विज्ञानेश्वरेण व्याख्यातम्। सर्वे ते तेन पुत्रेण पुत्रिणो मनुरब्रवीत् इति वर्तते। अस्य अयमभिप्रायो वर्तते इति यदि पञ्चसहोदरेषु एकस्य पुत्रः न भवति, चतुर्णां मध्ये यदि पुत्राः वर्तन्ते तर्हि अयम् एकः सहोदरः अन्यसहोदरस्य पुत्रमेव दत्तकपुत्रत्वेन स्वीकरणीयं भवति। अन्यान् पुत्रान् स्वीकर्तुं सः न समर्थो भवति इति तत्र तथा उक्तम् इत्यभिप्रायः इति विज्ञानेश्वरः एवं वदति। विज्ञानेश्वरः इति कश्चित् मुनिः
तस्य अयम् अभिप्रायः सहोदरेषु मध्ये एकस्य पुत्रः वर्तते चेत् अन्ये अपि पुत्रवन्तः भवन्ति, परन्तु तत्र दत्तकपुत्रस्वीकारविषये प्रथमप्राशस्त्यं पुनः पुत्राः यदि भवन्ति तेषामेव स्वीकरणं योग्यम् इत्यस्मिन्नर्थे मनुः एवम् उक्तवान् इति विज्ञानेश्वरमुनेः अभिप्रायः। अत्र ज्ञातिष्वेव न चान्यतः इति वचनं मुख्यत्वप्रतिपादनपरम् तदाह वृद्धमनुः वंशजानाम् अभावे तु प्रशस्ता मातृवंशजा तदभावे सुतो दत्तो विहितो विधिनेतरा इति ज्ञातीनां कुलजातानाम् उत्तमा परिकीर्तिताः मध्यमा मातृकुलजा ह्यदमा परगोत्रजाः स्वकल्पोक्तविधानेन दत्तपुत्रपरिग्रहः गोत्रान्तरप्रविष्टास्तु संस्कार्यास्तत्कुलेन तु जननेनैव पितरः दानेनैव निवर्तिताः दत्तस्य परिवेतृत्वम् आशोचं दाय एव च श्रितगोत्रात्तु संग्राह्यं श्रौतं स्मार्तं तथैव च एतदुच्यते। ज्ञातृषु एव ये ज्ञातयः इति सन्ति तेभ्यः एव दत्तकपुत्रस्य स्वीकारो भवेत्। एतद्व्यतिरिक्ततया न करणीयम् इति पूर्वम् उक्तम्। ज्ञातिष्वेव न चान्यता इति पूर्वम् उक्तम्। तस्य अभिप्रायः एवं वर्तते इति वृद्धमनुः एवं वदति। ज्ञातिभिः यः पुत्रः यं पुत्रं वयं स्वीकुर्मः सः दत्तकपुत्रो भवति स तु मुख्यः इत्यभिप्रायेण इदं वाक्यं प्रवर्तते। एतस्मिन् विषये मनुः एवं वदति वंशजाः अस्मद्वंशजाः सहोदरपुत्राः यदि न उपलभ्यन्ते तदानीं किं करणीयम्? दत्तकस्वीकरणार्थम् एते यदि न उपलभ्यन्ते तर्हि मातृवंशे समुत्पन्नाः ये सन्ति ते दत्तकपुत्रस्य स्वीकारार्हाः भवन्ति। तेऽपि यदि न भवन्ति तर्हि अन्यं स्वगोत्रोत्पन्नं शास्त्रोक्तप्रकारेण दत्तकपुत्रत्वेन स्वीकर्तुं शक्यते। यदि स्वस्मिन्नेव कुले ज्ञातीनां मध्ये यदि दत्तकस्वीकारः भवति तर्हि स तु अत्यन्तम् उत्तमः भवति। तद्विहाय अन्येभ्यः यदि पुत्रस्वीकारः भवति दत्तकपुत्रः अयम् इति भवति तर्हि सः अधमः इत्युच्यते। मातृवंशात् दत्तकस्वीकारे